अथ 12 सर्गः। एवमाधर्षितः शूरः शूर्पणख्याखरस्ततः उवाच रक्षसाम् मध्ये खरः खरतरम् वचः। तवापमानप्रभवः क्रोधोऽयमतुलो मम न शक्यते धारयितुम् लवणाम्भ इवोल्बणम्। न रामम् गणये वीर्यान् मानुषम् क्षीणजीवितम् आत्मदुश्चरितैः प्राणान् हतो योऽद्य विमोक्ष्यते। बाष्पः सन्धार्यतामेष सम्भ्रमश्च विमुच्यता। अहम् रामम् सह भ्रात्रा नयामि यमसादनम् परश्वधः तस्याद्य मन्दप्राणस्य भूतले। रामस्य रुधिरम् रक्तमुष्णम् पास्यसि राक्षसी। सम्प्रहृष्टा वचः श्रुत्वा खरस्य वदनाच्युतम् प्रशशंस पुनर्मौर्ख्याद्भ्रातरम् रक्षसाम् वरम्। तया परुषितः पूर्वम् पुनरेव प्रशंसितः अब्रवीद्दूषणम् नाम खरः सेनापतिम् तदा 14 सहस्राणि मम चित्तानुवर्तिनाम् रक्षसाम् भीमवेगानाम् समरेष्वनिवर्तिनाम् नीलजीमूतवर्णानाम् लोकहिंसाविहारिणाम् सर्वोद्योगमुदीर्णानाम् रक्षसाम् सौम्यकारय। उपस्थापय मे क्षिप्रम् रथम् सौम्यधनूंषि च शरांश्च चित्रान् खड्गांश्च शक्तीश्च विविधाश्रिताः। अग्रे निर्यातुमिच्छामि पौलस्त्यानाम् महात्मनाम् वधार्थम् दुर्विनीतस्य रामस्य रणकोविद इति तस्य ब्रुवाणस्य सूर्यवर्णम् महारथम् सदश्वैः शबलैर्युक्तमाचचक्षेथ दूषणः। तम् मेरुशिखराकारम् तप्तकाञ्चनभूषणम् हेमचक्रमसम्बाधम् वैदूर्यमयकूबरम् मत्स्यैः पुष्पैर्द्रुमैः शैलैश्चन्द्रसूर्यैश्च काञ्चनैः माङ्गल्यैः पक्षिसङ्घैश्च ताराभिश्च समावृतम् ध्वजनिस्त्रिंशसम्पन्नम् किङ्किणीवरभूषितम् सदश्वयुक्तम् सोमर्षादारुरोह खरस्तदा। खरस्तु तन्महत्सैन्यम् रथचर्मायुधध्वजम् निर्यातेत्यब्रवीत् प्रेक्ष्य दूषणः सर्वराक्षसान्। ततस्तद्राक्षसम् सैन्यम् घोरचर्मायुधध्वजम् निर्जगामजनस्थानान् महानादम् महाजवम् उद्गरैः पट्टिशैः शूलैः सुतीक्ष्णैश्च परश्वथैः खड्गैश्चक्रैश्च हस्तस्थैर्भ्राजमानैः सतोमरैः शक्तिभिः परिघैर्घोरैरतिमात्रैश्च कार्मुकैः गदासि मुसलैर्वज्रैर्गृहीतैर्भीमदर्शनैः राक्षसानाम् सुघोराणाम् सहस्राणि 14 निर्यातानि जनस्थानात् खरचित्तानुवर्तिना। तांस्तु निर्धावतो दृष्ट्वा राक्षसान् भीमदर्शनान् खरस्याथ रथः किञ्चिज्जगाम तदनन्तरम् ततस्ताञ्छबलानश्वान् स्तप्तकाञ्चनभूषितान् खरस्य मतमाज्ञाय सारथिः पर्यचोदयत्। सञ्चोदितो रथः शीघ्रम् खरस्य रिपुघातिनः शब्देनापूरयामास दिशः सप्रदिशस्तथा। प्रवृद्धमन्यस्तु खरः खरस्वरो रिपोर्वदार्थम् त्वरितो यथान्तकः अचोचुदुत्सारथिमुन्नदन् पुनर्महाबलो मेघ इवाश्मवर्षवान्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 12 सर्गः।